समाधिपादः अथ समाधिपादः पतञ्जलि योगसूत्रः पतञ्जलि योगसूत्रः पतञ्जलि योगसूत्रः पतञ्जलि योगसूत्रः अथ योगानुशासनम् अथ योगानुशासनम् अथ योगानुशासनम् अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः योगचित्तवृत्तिनिरोधः योगश्चित्तवृत्तिनिरोधः योगचित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानम् तदा द्रष्टुः स्वरूपे अवस्थानम् तदा द्रष्टुः स्वरूपे अवस्थानम् तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यम् इतरत्र वृत्तिसारूप्यम् इतरत्र वृत्तिसारूप्यम् इतरत्र वृत्तिसारूप्यम् इतरत्र वृत्तयः पञ्चतयः वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः क्लिष्टा अक्लिष्टाः वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः वृत्तयः पञ्चतयः क्लिष्टाः अक्लिष्टाः वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः वृत्तयः पञ्चतयः क्लिष्टाः क्लिष्टाः प्रमाणविपर्यय प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः विकल्पनिद्रास्मृतयः प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः प्रत्यक्ष अनुमान आगमाः प्रमाणानि प्रत्यक्ष अनुमान आगमाः प्रमाणानि प्रत्यक्ष अनुमान आगमाः प्रमाणानि प्रत्यक्ष अनुमान आगमाः प्रमाणानि. Okay, till this much we have studied yesterday. Today we are going to discuss about the next sutra. What may be the next sutra? Just he has given definition for pramana. Okay. What is the next ruti we are going to study? Viparyaya.